नमस्ते भगिनी। नमस्ते भगिनी, कथमस्ति? खुशिनी अस्मि भगिनी। नाइस टू सी यू। सेम हियर। नमस्ते मनोज नमस्ते महोदय। मनोज महोदय। कथमस्ति महोदय? नमस्ते सुषमा भगिनी। नमस्ते। नमस्ते श्रीलक्ष्मी। सिद्धा अस्ति? मन्ये। समीचीनम्। आचार्याः अपि आगच्छन्ति। निमेषद्वयं यावत् पश्यामः। अहमद्य मोबैल् नेट् मध्ये अस्मि। इण्टर्नेट् एवं समस्या स्यात्। अहं ग्रामे अस्मि। अस्तु, चिन्ता नास्ति, सम्यक् एव गच्छति। भवत्याः मार्गदर्शकः कः अस्ति? सूर्यनारायण आचार्य। एवं वा? सूचयामि, तानपि सूचयामि, कदाचित् आगच्छेत्। अस्तु। आरम्भं करोमि वा? वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। नमस्ते। मम टर्म् प्राजेक्ट् अहमधुना प्रेजेण्ट् करोमि। मम विषयः आसीत् वैदिकदृष्ट्या मनुष्येभ्यः स्वास्थ्यसंरक्षणाय भावनानां योगदानम् इति।
what is the contribution of emotions in the maintaining of well-being for human beings according to Vedas. आदौ तु वैदिकदृष्टिः का इति द्रष्टव्यं, वेदस्य तात्पर्यं कुत्र अस्ति इति। तदा एव वयम् अवगन्तुं शक्नुमः भावनानां स्थानं कुत्र अस्ति इति। वेदस्य तात्पर्यं कुत्र अस्ति? वयं किं चिन्तयामः? अत्र एकं विश्वं वर्तते, विश्वं सर्वदा आसीत्। अत्र विश्वे किम् अस्ति? पृथ्वी अस्ति। तत्र एकस्मिन् देशे अहं जातः, प्रतिनित्यं प्रातः आरभ्य रात्रिपर्यन्तं कार्यं करोमि, रात्रौ स्वपिमि, पुनः तत्र स्वप्ने यदा स्वपिमि तदा अहं मनसि स्वप्नं पश्यामि, अनन्तरं किमपि न स्मरामि, गाढनिद्रां करोमि, किन्तु विश्वं तु तथैव भवति। अहं पुनः किं करोमि? पुनः उत्थानं करोमि, कार्यं करोमि इति वयं चिन्तयामः। किन्तु वेदः वदति एतत्तु कल्पना एव, भवान् किं चिन्तयति तद् अजम्पशन्स्, तत्र प्रमाणं नास्ति, विचारम् अकृत्वा एव एवं वदति इति। पुनः वेदः वदति यत् अहं वदामि तत्र नूतनतया किमपि प्राप्नोति इति न वदामि, किन्तु अनुभवे यत् वर्तते तदेव अहं स्मारयामि इति दृष्टेः अस्माकम् अनुभवस्य समीपं नयति वेदः। अतः किं वेदः वदति? अहम् इति यत् वदति भवान् तदेव आधारः। अहं भूत्वा किं पश्यामः? जगत् पश्यामः। अतः एव वदामि अहं पश्यामि, अहं शृणोमि, अहम् अस्मि, अहं करोमि इति। सर्वं विश्वं इन्क्लूडिङ्ग् जीवः। इदानीं मम कृते आदौ प्रथमः जीवः वर्तते श्रीलक्ष्मीः। अतः एतत् जीवं पुरतः स्थापयित्वा अहम् इति व्यवहारः यत् क्रियते तस्मिन् सम्पूर्णं विश्वं श्रीलक्ष्मीं इन्क्लूड् कृत्वा दृश्यते। पुनः यत् अहं वदामि स्वपिमि इति, तत्र स्वप्नं यदा पश्यामि अस्मिन्नेव विश्वे न पश्यामि, किन्तु नूतनतया मयि एव स्वप्नप्रपञ्चः निर्माति। आत्मा एव स्वप्नप्रपञ्चं निर्माति। तत्र नूतनः जीवः भवति, सः जीवः स्वप्नं पश्यामि, सर्वं विश्वम् अत्र एव अस्ति, एवमेव अस्ति इति अनुभवति। एवं प्रचलति अहम् इत्यस्मिन् आत्मनि अवस्था। अतः सर्वं विश्वं कुत्र भवति? आत्मनि दृश्यते, पुनः आत्मनि एव लीयते। सः आत्मा अहम् इति परिचयः वयं प्राप्नुमः इत्येव वेदस्य तात्पर्यम् अस्ति। यदा कदापि पश्यामः अस्माकम् अनुभवः एवमेव अस्ति। अहं जाग्रत् प्रपञ्चं पश्यामि, अहम् एव स्वप्नं पश्यामि इति। यदि स्वप्नं दर्शनसमये श्रीलक्ष्मीः तत्र भवति चेत् अत्र कः स्वपिति? जाग्रति अधुना शयनं कः करोति? अहमेव करोमि खलु। अतः अहम् इत्यस्य स्थानं वयं सर्वदा कन्फ्यूजन् मध्ये स्थापयामः। एतत् कन्फ्यूजन् मौढ्यं निवारणम् एव वेदस्य तात्पर्यम्। यत्र जाग्रत् प्रपञ्चं पुनः स्वप्नप्रपञ्चं सर्वं दृश्यते, पुनः उभयम् अपि यस्मिन् लीयते सः एव नैज अहम् इति अस्माकम् अनुभवः अस्ति। सर्वेषामपि अनुभवः तथा एव अस्ति। अतः एतदेव तत्त्वं परमात्मसत्यम् इति वेदः वदति। यदि एतत् स्वीकृत्य गच्छामः चेत् सर्वदा सर्वत्र सर्वेषाम् अयमेव अनुभवः स्यात्। तदा एव वयं तत्त्वम् इति वक्तुं शक्नुमः। तदा एव अस्ति, सर्वस्य तदा एव अस्ति अनुभवः। अतः वेदस्य तात्पर्यं सर्वेषां कृते भवति।
अधुना तु प्रश्नः उदेति, यदि नैजरूपः मम नैजरूपः विश्वस्य आधारः आत्मा अस्ति चेत् अधुना दृश्यमानं यत् शरीरम् अस्ति, श्रीलक्ष्मीः इति यस्य शरीरम् अस्ति, मनः अस्ति, अधुना तु अहमहमिति तामेव अहं पुरः स्थापयित्वा व्यवहारं करोमि खलु। तस्य शरीरस्य अथवा तस्य जीवस्य पुनः विश्वस्य कः सम्बन्धः, मनसः पुनः विश्वस्य कः सम्बन्धः इति द्रष्टव्यं भवति। तत्र किम् उच्यते, यत् मूलस्वरूपम् अस्ति मम, यस्मिन् विश्वं दृश्यते, सः तु अहम् इति अस्माकम् अधुना नास्ति खलु। अनुभवः तथा अस्ति चेदपि ज्ञानं तथा नास्ति इत्यतः तस्य एव स्वरूपस्य थर्ड पार्टी कृत्वा परमात्मा विष्णुः इति वदामः। तथा एव आदौ वेदः परिचयं कारयति। परमात्मा विष्णुः यः अस्ति तस्मिन् अधुना किं दृश्यते, सर्वं विश्वं श्रीलक्ष्मीं पुरः कृत्वा सर्वं विश्वं परमात्मनि दृश्यते, पुनः परमात्मनि एव लीयते। यदा परमात्मनि दृश्यते, अस्य जीवस्य कृते कार्यं निर्वहणार्थं केषां साहाय्यम् अस्ति। यदि एकः जीवः अत्र कार्यं करोति चेत् एतेषां साहाय्यम् अत्यावश्यकं भवति। पृथ्वी, तत्र स्थावरजङ्गमपदार्थाः, प्राणी, पशु, पक्षिणः, पुनः तावदेव न, किन्तु देवताः दिवि ये भवन्ति तेषामपि साहाय्यम् अस्माकं कृते, जीवस्य कृते आवश्यकं भवति। यदि एतत् सर्वम् अस्ति चेदेव एकः जीवः अत्र स्थातुं शक्नोति, कार्यं कर्तुं शक्नोति, जीवितुं शक्नोति। अतः किम् उच्यते, परमात्मा विष्णुः एव व्यक्तरूपेण विश्वम् अभवत्। सम्पूर्णं विश्वमेव कर्माध्यक्षम् इति उच्यते। अस्माकं कर्मणः अध्यक्षं किम् इत्युक्ते विश्वं, सर्वं विश्वं। यत्किञ्चिदपि लघुकार्यं वयं कुर्मः, पश्यामः, चिन्तयामः, भावयामः, यत्किञ्चिदपि कुर्मः, सर्वं विश्वं तत्र इन्वाल्व् भवति। वयं तु कल्पनापि कर्तुं न शक्नुमः। यदि अहं दुःखम् अनुभवामि, सुखम् अनुभवामि चेत् अधुना किं चिन्तयामः, अहमेव अनुभवामि, एकाकिनी एव अस्मि इति। तथा नास्ति। वेदः वदति सम्पूर्णं विश्वं तत्र भागं वहति। यदा कदापि एकाकी अथवा एकाकिनी स्थातुमेव न शक्यते इति। अतः किम् उच्यते, परमात्मा यः विष्णुः अस्ति अव्यक्तरूपेण भवति, तदा एव वयमपि वक्तुं शक्नुमः, अहं गाढनिद्रां कृतवान् अथवा कृतवती, किमपि न अनुभूतवती। तद् किम्, अहम् एकाकिनी नाम विष्णुरूपेण आसम्, अव्यक्तरूपेण आसम्। पुनः यथा जाग्रत् भवामि, विश्वं भवामि, विष्णुः एव विश्वरूपेण तत्र व्यक्तं भवति। अतः अधुना किं जातं, कः अस्ति सम्बन्धः विश्वस्य, मनसः, शरीरस्य, जीवस्य वा सम्बन्धः कः इत्युक्ते, जीवस्य भागद्वयम् अस्ति। एकं तु साक्षात् परमात्मा, यस्य अहम् अधुना अहम् इति व्यवहारं करोमि। यत्र अहमहम् इति परिचयं करोमि तद् सर्वदा परमात्मा एव। पुनः द्वितीयः भागः कः, विश्वस्य भागः। शरीरं, मनः, भावना, शरीरं, थाट्स्, प्रत्ययाः, पुनः भावनाः, सर्वं विश्वस्य भागः अभवत्। अतः यदा कदापि वयं पश्यामः, किं कुर्मः, किम् अभवत्, किं सर्वदा भवत् अस्ति, विष्णुरूपेण भवामः, तदा वयं किं परिचयं कुर्मः, गाढनिद्रां कृतवती।
अथवा विश्वरूपेण भवामः तदा जाग्रत् भवामि। एवमेव अस्ति सर्वेषाम् अनुभवः। अतः वेदः किं करोति, किं लक्ष्यं, जीवनस्य लक्ष्यं, जीवस्य कृते लक्ष्यं किम् इति प्रश्नः तत्र उत्तरं किं वदति, अस्माकं सर्वेषां स्वरूपस्य मिथ्याज्ञानं वर्तते। स्वरूपं नाम बिट्टु होगदले इरुव सम्बन्ध। यथा अग्नेः उष्णत्वम् अस्ति, तद् पृथक्तया अपि कर्तुं न शक्नुमः, पुनः बहिः तत्र स्थापयितुमपि न शक्नुमः। अग्नेः पुनः उष्णत्वस्य सम्बन्धः पृथक्तया कर्तुमेव न शक्नुमः, तद् स्वरूपम् इति वदामः। तथा एव अस्माकमपि स्वरूप अस्ति। किम्? अहमात्मा, नित्यशुद्धमुक्तबुद्धस्वरूपः। तस्य अस्माकं ज्ञानं नास्ति। यावत् पर्यन्तं स्वरूपस्य मिथ्याज्ञानं भवति तावत् पर्यन्तं विश्वस्य अपि अविद्या भवति। विश्वे किं मम स्थानं, कथं एतत् देवतानां साहाय्येन अहं व्यवहारं कर्तुं शक्नोमि, देवतानामेव साहाय्येन कथं वा अहं मोक्षं नाम आत्यन्तिकमोक्षः न, प्रतिनित्यमोक्षं प्राप्येम। कथं? रागस्य मोक्षः, द्वेषस्य मोक्षः, क्रोधस्य मोक्षः, कामस्य मोक्षः, पुनः दुःखस्य मोक्षः। एवं प्रतिनित्यं वयं बेटर् भवितव्यं मोक्षः आवश्यकः। अतः विश्वस्य पुनः मम कः वा सम्बन्धः, कथं देवतानाम् अहं साहाय्यं स्वीकर्तुं शक्नोमि इत्यस्य ज्ञानमपि न भवति। यावत् पर्यन्तम् एषा स्थितिः भवति तावत् पर्यन्तं मयि एव कामः भवति। किमर्थम्? अहं भिन्नः, विश्वं भिन्नः, अहं विश्वे गत्वा किमपि प्राप्तव्यम् अस्ति इति कामः भवति। यावत् पर्यन्तं कामः भवति तावत् पर्यन्तं क्रोधः अवश्यं भवत्येव। एतौ द्वौ अपि किं कुरुतः? अस्माकं जीवरूपेण एव व्यवहारं कर्तुं प्रेरयतः। अन्यथा यत् जीवस्य लक्ष्यम् अस्ति, अहमस्मि नित्यशुद्धमुक्त स्वरूपः आत्मा इति, तस्य परिचयम् एव न भवितुम् अर्हति। अतः वेदः वदति जीवनस्य लक्ष्यं कथं? धर्मः, अर्थः, कामः। एतद् यथा पितरि बालकौ स्तः अत्र, तथा धर्मः, अर्थ पुनः काम द्वौ अपि धर्मम् आधारीकृत्य एव भवितव्यम्। पुनः एतत् मनुष्यजन्मनः कृते एव उपलब्धम् अस्ति मोक्षमार्गः। मोक्षः एव गत्वा प्राप्तव्यं। मार्गः कः? भक्तिमार्गः। अतः एतद् यत् अस्ति मार्गः सूचितं वेदेन, तस्मिन् मार्गे यदि वयं प्रयाणं कुर्मः तदा भक्तिः एव गरीयसी। तत्र भक्तिः नाम का इति अग्रे वयं पश्यामः। अतः इदानीं पूर्वं नाम कन्सैस् रूपेण यदि वदामः चेत्, वेदस्य विज्ञानं किं कुत्र अस्ति? धर्मः, कर्म, ब्रह्म इति। धर्मः नाम यत् कार्यं वयं कुर्मः तत् सर्वम् अपि अहमस्मि नित्यशुद्धबुद्धमुक्तस्वरूपः इति परिचयार्थम् एव करणीयम्। यद्यत् कार्यं तन्निमित्तं भवति तत् सर्वम् अपि, तानि सर्वाणि अपि कार्याणि धर्मः इति वदामः। अतः धर्मः, कर्म, ब्रह्म। ब्रह्म नाम स्वस्वरूप, यस्मिन् विश्वम् अस्ति, यस्मिन् अहमपि अस्मि, स्वस्वरूपम् इति यद् वदामः सः एव ब्रह्म इति। इदानीं यदि प्रश्नः भवति अत्र, यदि धर्ममार्गेण न गच्छामः चेत् किं वा भवति इति। तत्र उदाहरणरूपेण अस्माकम् इतिहासः एव अस्ति। किं जातं? यथा यदि बालकः वा भवतु,
वृद्धः वा भवतु, भारतीयः वा भवतु, अन्यदेशीयः वा भवतु, यः कोऽपि भवतु, यदि अग्निं स्पृशति चेत् अग्निं तम् अवश्यं दहति एव, सः एव धर्मः इति। नाम यः कोऽपि पुनः यः कोऽपि तृष्णा अस्ति चेत् सः जलं पिबति चेत् जलं किं करोति? तस्य निवारणं करोति। अतः देहं कालातीतः पुनः किम् अवस्थातीतः सन् प्रकृतिः यत् पालयति सः एव धर्मः इति वदामः। ये केऽपि वा भवतु धर्मं न पालयति चेत् अवश्यं सङ्कटे भवन्ति एव। तत्र दशरथस्य का गतिः अभवत्? दशरथस्य शापः सञ्जातः। पुनः सीतायाः सीता नष्टा जाता। पुनः धर्मराजः राज्यभ्रष्टः जातः। किमर्थं? धर्मस्य किञ्चित् तत्र इतस्ततः अभवत्। अतः अधुना अपि यदि त्रेतायुगे द्वापरयुगे त्यजतु, अधुना अपि धर्मः कुत्र लभ्यते इति प्रश्नः भवति चेत् धर्मः प्रकृतौ सर्वदा भवत्येव। अतः यदा कदापि वयं धर्मसम्मूढाः भवामः, अस्माकं कृते कोऽपि न भवन्ति इति अस्ति स्थितिः अस्माकं, तदा एव किम् उच्यते? किमर्थं प्रतिनित्यं सन्ध्यावन्दनं करणीयं, जपः करणीयः, अथवा देवतायाः आराधनं करणीयम् इति उच्यते चेत्, यदि मनः देवताभिः सह लग्नं भवति तदा धर्मस्य शिक्षणं प्राप्नुमः। यदा धर्मस्य शिक्षणं प्राप्नुमः तदा भक्तिमार्गः मिलति। एवमस्ति स्थितिः। अतः वयं किं कुर्मः? अस्माकं सर्वं सम्प्रदायः एतस्य विषयस्य आधारीकृत्य एव अस्ति। यत्किञ्चित् वयं पश्यामः, अस्माकं कृते द्वारं, भित्तिः, पुनः मृत्तिका, पटः, किमपि वृक्षाः, अनन्तरं गृहं, मातापितरौ, गुरुः, विद्या, किमपि स्वीकरोतु, सर्वं देवमयम् इति वयं वदामः। अतः अस्ति प्रतिनित्यं वयं किमर्थं वदामः? मनः यदा विश्वं पश्यति तदा तत्र देवतारूपेण लग्नं भवेत्, तदा एव मनसः शान्तिः लभ्यते। तदेव सः एव सम्बन्धः अस्ति विश्वस्य पुनः अस्माकं मनः। अतः एव अस्माकं इतिहासे अपि द्रष्टुं शक्नुमः। आञ्जनेयः वा भवतु, प्रह्लादः वा भवतु, अर्जुनः वा भवतु, द्रौपदी, पुनः विभीषणः, विदुरः, ते किं कृतवन्तः? यद्यपि तेषां ज्ञानमासीत्, किम् आत्मरूपेण वयं स्वयं परमात्मा, विश्वस्य आधारः विष्णुः एव। किन्तु यदा जीवरूपेण भवामः तदा सर्वेषां कृते एवमेव भवेत् आधारः। देहदृष्ट्या तु दासोऽहम्। यदि देहदृष्ट्या अहं व्यवहारं करोमि तर्हि अहं परमात्मनः दासः। जीवदृष्ट्या तु त्वदंशकः। जीवं नाम शरीरं, मनः, बुद्धेः। तत्र यत्र अहम् इति परिचयं करोमि तद् जीवदृष्टिः भवति चेत् अहं परमात्मनः अंशः। तत्त्वदृष्ट्या त्वमेव अहं। यदि तत्त्वं पश्यामि चेत्, स्वरूपदृष्ट्या पश्यामि चेत् अहं परमात्मा इति भिन्नः न, वयम् एकः एव इति मे निश्चिता मतिः। प्रतिनित्यम् एवमेव वयं कोडिङ्ग् कृत्वा बहिः गन्तव्यं व्यवहारार्थं। तदा एव यदा कदापि मनः अदृढं भवति अथवा सङ्कुचितं भवति अथवा दुःखं खिन्नम् अनुभवति, कुतः वयं एनर्जी ड्रा कर्तुं शक्नुमः इति मनसि झट् इति भवति। अतः किम् उच्यते? मोक्षकारणसामग्रीणां भक्तिरेव गरीयसी, स्वस्वरूप अनुसन्धानं भक्तिरित्यभिधीयते। विवेकचूडामणिकारः एवं वदति, भक्तिः नाम कः? भक्तिः नाम का? स्वस्वरूप अनुसन्धानं।
यथा अहम् अस्मि तस्य परिचयः अस्माकं कृते व्यवहारकरणसमये आवश्यकं भवति। वयं यदि अहं लेज़ी अस्मि, अहम् उपयोगाय न अस्मि, अथवा यदा कदापि तत्र किम् उच्यते, अहङ्कारः इति उच्यते, अभिमानः इति उच्यते, तद् अस्मत् दूरः भवेत्। यदा वयं व्यवहारे भवामः तदा। अतः स्वस्वरूप अनुसन्धानं, यथा अहम् अस्मि तस्य परिचयं व्यवहारकरणसमये अस्माकं कृते आवश्यकं। सा एव भक्तिः इति उच्यते। इदानीं प्रश्नः भवति, एतत् साधनं तु बहु कठिनं भवति। व्यवहारकरणसमये पेशन्स् अधिकं भवेत्, पुनः प्रीतिः अधिका भवेत्, पुनः डिटाच्मेण्ट् भवेत्, एवमेवं सर्वं भवति चेत् कथं व्यवहारं कर्तुं शक्नुमः? सर्वे अपि तथा न सन्ति खलु इति प्रश्नः भवेत् एव। अतः किम् उच्यते, यदि अस्माकं कृते तत्र आल्टर्नेटिव् नास्ति इत्येव वेदस्य अथवा अस्माकम् इतिहासस्य उत्तरं भवति। सर्वेषां मनुष्याणां कृते अयमेव मार्गः। भक्तिं पुरः कृत्वा एव वयं व्यवहारं करणीयम्। अन्यथा किं भवति इति प्रश्ने किं जातं रामायणे? एकक्षणं तत्र अस्माकं दृष्टिः का? स्वयं प्रकृतिः एव सीतारूपेण आगता, परमात्मा एव रामरूपेण आगतः। किमर्थं? मनुष्याणां कृते के सन्दर्भाः भवन्ति, काः परिस्थितयः भवन्ति, तेषां निवारणं कथं करणीयम् इति पाठं कर्तुम् एव ते मनुष्यरूपेण आगतवन्तः। यदि जीवरूपं स्वीकृत्य साक्षात् परमात्मा प्रकृतिः एव आगच्छति चेदपि तेषां कृते एवं कामस्य, क्रोधस्य तत्र इन्फ्लुयेन्स् भवति चेत् अस्माकं का गतिः भवेत् इति रिमैण्ड् कर्तुम् एव अस्माकं कृते इतिहासः भवति। एकक्षणं वयं पश्यामः, तत्र दण्डकारण्ये किं सञ्जातं। यदा सीतामाता हरिणं पश्यति, किं भवति तस्यायाः मनसि? तद् आवश्यकं मम कृते, कामः सञ्जातः। अत्र प्रश्नः उदेति, कः आसीत् तया सह? लोकाभिरामः श्रीरामः एव आसीत्। तथापि सा किमर्थं मृगम् अपेक्षितवती? तत्र प्रश्नः करणीयः खलु। पुनः अस्ति, लक्ष्मणः तया उपेक्षः कृतः। लक्ष्मणः वदति, एषः मारीचः, मृगः न, हिरण्यमृगः भवितुं न अर्हति। तथापि सा उपेक्षं करोति। पुनः लक्ष्मणस्य वचने न विश्वसिति अपि। सा बिलीव् एव न करोति। तथा भवति तस्याः मनः। पुनः किं भवति? अपरः प्रश्नः का? किमर्थं लक्ष्मणम् अवाच्यैः पदैः निन्दितवती? वयं सर्वे जानीमः। सा किं वदति? मम उपरि भवतः दृष्टिः सम्यक् नास्ति, अतः एव भवान् रामं दूरं कर्तुम् इच्छति, तथा किमपि वदति सा। किमर्थं? सीतामाता ऊहापि वयं कर्तुं न शक्नुमः। किमर्थं? पुनः परः प्रश्नः भवति, सर्वं जानाति श्रीरामः, साक्षात् परमात्मा एव, तथापि सीतायाः इच्छां पूरयितुम् उद्युक्तवान् सः। किमर्थं सः अपि तथा करोति? सीतायाः कृते सः वदेत् खलु, तथा न करोति सः। किमर्थम्? अन्तिमः प्रश्नः भवति, सीता कामायाः मनः दत्वा सः तु क्रोधाविष्टा भवति। पुनः तस्याः गतिः का जाता? अनन्तरं परिणामः कः जातः इति सर्वेषाम् अपि यतः एव अस्माकं ज्येष्ठाः वदन्ति, कर्मणा बाध्यते बुद्धिः, बुद्ध्या कर्म न बाध्यते। यत् कर्म वयं कुर्मः तत् कर्म एव
बलिष्ठः भवति, बलिष्ठं भवति, तेन बुद्धिः बाध्यते। इंटेलिजेंट भवति चेदपि कर्म तम अभिभवति। पुनः ಎಷ್ಟೇ ಇಂಟೆಲಿಜೆಂಟ್ ಇದ್ರೂ ಸಹ ತಸ್ಮಿನ್ ಕ್ಷಣೆ ನ ಚಿಂತಾಂ ಕರ್ತುಂ ಏವ ಶಕ್ನೋತಿ। ಸುಬುದ್ಧಿರಪಿ ಯದ್ ರಾಮೋ ಹೈಮಂ ಹರಿಣಂ ಅನ್ವಗಾತ್। ರಾಮಸ್ಯ ಬುದ್ಧಿಃ ಕಥಮ್ ಆಸೀತ್? ಸಹ ತು ವಿವೇಕವಾನ್ ಆಸೀತ್, ತಥಾಪಿ ಕರ್ಮವಶಾತ್ ಸಹ ಹರಿಣಂ ಏವ ಅನ್ವಗಾತ್। ಅಧುನಾ ಕಿಂ एतत् प्रसंगं स्वीकृत्य वयं उत्तरं दातुं प्रयत्नं कुर्मः। प्रथमः प्रश्नः कः आसीत्? लोकाभिरामः श्रीरामः भर्तृरूपेण सन्नपि किमर्थं सीता मृगम् अपेक्षितवती इति। अतः उच्यते यदा कामेन मनः अपकृष्टं भवति तदा बुद्धेः नाशः भवति। किं भवति तदा? किमर्थम् इति यत् विवेकरूपेण प्रश्नं कर्तव्यं भवति, तस्याः विवेकशक्तेः नाशः भवति। अतः कामः सर्वदा धर्मारूढः भवेत्। अतः भगवद्गीतायामपि किं वदति श्रीकृष्णः भगवान्? धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। धर्माविरुद्धः कामः भवेत्। अतः धर्मः कदा भवति? अस्माकं तत्र विवेकः भवेत्। किमर्थम् अहम् इच्छामि, कदा इच्छामि, तत्र यदि प्रश्नस्य उत्तरः भवति चेदेव अग्रे गन्तव्यम्, अन्यथा न गन्तव्यम्। द्वितीयः प्रश्नः कः आसीत्? तया लक्ष्मणः किमर्थः उपेक्षः कृतः? सीतया लक्ष्मणः उपेक्षः कृतः। अतः उच्यते तृष्णया मतिश्छाद्यते इति चाणक्यनीतिः प्रसिद्धा अस्ति। तद्वत् सीतायाः अपि मतिः हृता। यत्र पूर्वं वयं दृष्टवन्तः, सीता वा भवतु रामः वा भवतु अग्निं स्पृशति चेत् दहति एव। तथा एव यः कोऽपि वा भवतु विश्वे नियमस्य उल्लङ्घं न करणीयम्। पुनः तृतीयः प्रश्नः आसीत्, सा लक्ष्मणस्य वचने कुतो न विश्वसति स्म? यदा कामारूढं भवति मनः, न पश्यति न जन्मान्धः, न पश्यति च जन्मान्धः। जन्मनि अन्धः यः अस्ति सः न पश्यति। तथा एव कामान्धः नैव पश्यति। यदि कामेन अन्धः भवति सः अपि न पश्यति। मदोन्मत्ता न पश्यन्ति। मदोन्मत्ताः ये भवन्ति, मदेन उन्मत्ताः भवन्ति, ते अपि न पश्यन्ति। अर्थी दोषं न पश्यति इति। अतः सीतायाः परिस्थितिः एवमेव आसीत्। तस्याः विवेकदृष्टिः नष्टा अभवत्। अपरः प्रश्नः, सा किमर्थं लक्ष्मणम् अवाच्यैः पदैः निन्दितवती? तदेव भवति खलु भगवद्गीतायाः, क्रोधात् भवति सम्मोहः, बुद्धेः सम्मोहः। सम्मोहः नाम वैचित्यं, कन्फ्यूजन्, किं करणीयं किं न करणीयं, किं वक्तव्यं किं न वक्तव्यम् इति न चिन्तनं भवत्येव। स्मृतिविभ्रमः भवति। यदा स्मृतिविभ्रमः भवति नाशः तु अत्यवश्यं भवत्येव। अतः अपरः प्रश्नः कः आसीत्? श्रीरामः किमर्थं तस्याः इच्छां पूरयितुम् उद्युक्तवान्? अतः एव वदन्ति खलु, यथा धेनुसहस्रेषु वत्सो गच्छति मातरं, तथा यच्च कृतं कर्म कर्तारम् अनुगच्छति इति। अस्माकं कृते पाठः श्रीरामेण दत्तः अस्ति। पश्यन्तु, कर्म बलवत्तरं भवति। अतः यदि कर्म कर्तव्यं चेत् कर्मयोगरूपेण कुर्वन्तु। अन्यथा इदं विश्वं मम बुद्धिमेव अपहरति चेत् तेषां कृते किं वा करोति इति पाठं कर्तुमेव अयं सन्दर्भः निर्मितः। पुनः कामाय मनः दत्वा क्रोधाविष्टा सती सीतायाः गतिः का जाता? अतः उच्यते, नास्ति कामसमो व्याधिः, नास्ति मोहसमो रिपुः। व्याधिः बहिः व्याधि आगच्छति चेत् तस्य निवारणं कर्तुं वा शक्नुमः, किन्तु कामः मनसि विद्यमाना व्याधिः अस्ति। अतः उच्यते
मोहसमो रिपुः शत्रुः नास्ति, कामसमः व्याधिः नास्ति, नास्ति कोपसमो वह्निः। वह्नि दहति चेत् तस्य कृते नास्ति, तस्मात् अपेक्षया अपि कोपः अस्मान् दहति। नास्ति ज्ञानात् परं सुखम्। अतः ज्ञानम् एव मनुष्याणाम् अधिकारः, ज्ञाने एव अस्माकम् अधिकारः अस्ति। अतः किम् उच्यते अस्माकं शास्त्रेषु, मनः एव मनुष्याणां कारणं बन्धमोक्षयोः। बन्धाय विषयासङ्गी, मुक्त्यै निर्विषयं मनः। मनसः विद्यमानाः ये भावनाः सन्ति ते एव अस्माकं कृते बन्धं वा कारयन्ति, मोक्षं वा कारयन्ति। एकः एव कुञ्चिका भवति। तालम् एकत्र कुञ्चिकाम् एक डैरेक्षन् मध्ये यूस् कुर्मः चेत् सः तत् लाक् करोति, डैरेक्षन् मध्ये एव ओपन् करोति। तथा एव अस्माकं मनः यत् अस्ति, भावनानां सागरः, तस्य कथम् उपयोगः कर्तव्यः, सः तदेव मनः मोक्षाय कारणं भवति इति। अत्र पुनः प्रश्नः भवति, यदि आशा नाम जीवनार्थं व्यवहारार्थम् आशा एव अस्माकम् अथवा भावनाः एव तळहदि फौण्डेशन् भवति। यदि ते एव न भवन्ति चेत् कथं वा परस्परं सम्बन्धः सिद्ध्यति इति प्रश्नः उदेति। अतः तत्र किम् उच्यते, अस्माकम् अधुना परिस्थितिः का अस्ति, वयं सम्पूर्णतया मनुष्याः अपि न सन्ति, सम्पूर्णतया पशवः अपि न सन्ति। पशवः अन्ते वर्तन्ते, मनुष्यस्य देहमस्ति। अतः एव झट्टिति कोपः आगच्छति, झट्टिति भयम् आगच्छति, अथवा झट्टिति उल्लासः भवति, झट्टिति दुःखं भवति। तद् सर्वं यत् प्राणिषु सन्ति तथा एव अस्माकम् अपि अस्ति। अतः अधुना तु मिश्रणरूपेण वयं स्मः। ह्यूमानिमल्स् इति तत्र मया निर्मितं नूतन टर्म्, ह्यूमन् एनिमल्स् काम्बिनेशन्, ह्यूमन् बाडी एनिमल्स् मनः। किं लक्ष्यं, ह्यूमन् बीइङ्ग् इति वदामः। बीइङ्ग् ह्यूमन्, सर्वदा अस्माभिः बीइङ्ग् ह्यूमन् साधनीयं। धर्मः एव तत्र अस्माकं कृते प्रयोजनं भवति। अन्यथा वयं मनुष्यरूपेण पशवः एव स्मः, भवामः अपि। अतः किम् संसारस्य वयं तु सर्वदा अन्येषां अन्येभिः सह एव जीवनं कुर्मः। अतः किं भवितव्यं, प्रिन्सिपल्स्, नार्त् स्टार् प्रिन्सिपल्स् किं भवितव्यं संसारस्य कृते इत्युक्ते, एकं तु वयं सर्वदा मनसि स्थापनीयं यत् मनसा बुद्ध्या अन्तःकरणेन अस्माकं परस्परं किमपि सम्बन्धः नास्ति। अतः एव वयम् अधुना तु विवशाः स्मः, अहं कथं वा अन्येभ्यः शान्तिः ददामि, चिन्तनं ददामि, पुनः कौन्सिलिङ्ग् करोमि, न शक्यते। थॉट ट्रान्स्फर्, एक्स्पीरियन्स् ट्रान्स्फर् एंड एमोशन ट्रान्स्फर् न कर्तुं शक्यते। सः एव प्रूफ् अस्ति सम्बन्धः तथा नास्ति इति। तर्हि किं, यत् प्रारब्धम् अस्माकं कर्म अस्ति तत् एव अस्मान् अग्रे नयति। कर्मवासना सर्वान् प्रेरयति। अतः एव वयं एकस्मिन् एव कुटुम्बे बहवः बालकान् पश्यामः, किन्तु तेषां व्यवहारः, संस्कारः भिन्नभिन्नरूपेण भवति। पुनः सर्वे अत्र स्व आत्मसाक्षात्कारार्थम् एव जन्म प्राप्तवन्तः। सर्वे अपि यत्र कुत्रापि गच्छामः, सर्वे किं वदन्ति, अहम् आनन्देन भवितव्यं, मम सुखम् अपेक्ष्यते, अहं दुःखं न इच्छामि, अहं सर्वदा इन्स्पिरेशनल् भवितुम् इच्छामि इति सर्वे वदामः। सः एव प्रूफ् अस्ति
सर्वे अपि अत्र अहं कः, मम मूलं किम् इति एक्स्पीरियन्स् कर्तुमेव वयम् अत्र स्मः। पुनः प्रवृत्ति, किमर्थं संसारः तर्हि, अस्माकं व्यवहार किम् अस्ति, तत् सर्वं किमर्थं दीयते न इत्युक्ते प्रवृत्तिनिवृत्ति धर्मपालनाय। प्रवृत्ति नाम सर्वं प्रोफेशनल्, वयं बहिः किं कुर्मः, सर्वेषामपि कार्यमस्ति, माता वा भवतु, पिता वा भवतु, स्टूडेण्ट् वा भवतु, पुनः टीचर् रूपेण कार्यं कुर्मः, वैद्यः भवति, सोल्जर् भवति, सर्वेषां किमपि वा अस्ति समाजे कार्यं, तद् प्रवृत्तिमार्गः। निवृत्तिमार्गः कः? यदा अहम् इंजिनियर् रूपेण कार्यं करोमि, ततः उपरि अहं ह्यूमन् अस्मि, मनुष्यः अस्मि, जीवः अस्मि। अतः जीवस्य कृते किं निमित्तम् अस्ति, किम् अस्ति प्रयोजनं, तद् साधनाय एव मम कृते इंजिनियर् कार्यम् अस्ति। जीवस्य कृते किम् आवश्यकं, तत् साधनाय एव अहं वैद्यः अस्मि। अतः तद् प्रवृत्ति। निवृत्तिधर्मः, निवृत्ति नाम किम् आवश्यकं जीवस्य कृते? फुल्फिल्मेण्ट् आवश्यकं, शान्तिः आवश्यकं, पुनः साटिस्फाक्षन् आवश्यकं। तद् यत्र नास्ति, अहं वैद्यः वा भवामि, प्रैम् मिनिस्टर् वा भवामि, कुत्रापि मम तत्र न भवति साधनं। पुनः परेषां व्यवहारः बुद्धिः कर्मणि वा अस्माभिः नियन्त्रयितुम् अशक्यं। वयं चेञ्ज् अन्येषु न दातुं शक्नुमः। अतः किम् उच्यते? परमात्मा सर्वेषां केन्द्रः स्यात्। संसारे अहं भवतः कृते भवामि, भवान् मम कृते भवतु इति चिन्तनं न प्रेरयति। मम तव अपि आधारः परमात्मा। अतः एव भगवद्गीतायां कृष्णः अपि वदति, ये मम सेण्टर् कृत्वा जीवन्ति तेषां कृते किं भवति? क्षिप्रं भवति धर्मात्मा। धर्म नाम स्टेबिलिटी फैक्टर, यत् अस्ति शरीर मन बुद्धि, तस्य बैलेन्स् रूपेण कार्यं निर्वहणं धर्मः। क्षिप्रं भवति धर्मात्मा। पुनः शश्वत् शान्तिं निगच्छति, शान्तिं सः प्राप्नोति। कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। भक्तः यः अस्ति मम, सः न प्रणश्यति। अतः सर्वेषां कृते आधारः। अहं किं वक्तव्यं मम बालानां कृते? भवतः आधारः अस्ति परमात्मा, मम आधारः अपि अस्ति परमात्मा। वयं सर्वे मिलित्वा कथं परमात्मा स्वरूपः अस्माकं हृदये अस्ति, तस्य अनुभवार्थम् एव सर्वं कार्यं वयं कुर्मः इति लक्ष्यं स्थापनीयम्। अतः वेदः किं वदति? भावनाः ये सन्ति, संसारस्य आधारः एव भावनाः। यदि भावनाः न भवन्ति चेत् मनुष्यः किं राक्, शिला इव भवति। तथा न भवितव्यं। भावनाः एव देवताः इति वेदः वदति। तत्र बह्व्यः देवताः तत्र ऐडेण्टिफिकेशन् कृताः सन्ति। मन्युः, श्रद्धा, दानं, तपः, मेधा, प्रज्ञा, कामः, सत्यं, दमः, शमः, धर्मः, ते भावना देवताः इति एव व्यवहारः दृश्यते एतेषां वेदे। तत्र मया स्वीकृतं सूक्तम् आसीत् मन्युसूक्तम् इति। मन्युः अस्माकं सहजरूपेण वर्तते। मन्युः नाम क्रोधः। वेदस्य दृष्टिः उत्कृष्टा अस्ति। मन्युः अपि अस्माकं कृते आवश्यकम्। अतः एव वाल्मीकिः अपि यदा रामस्य तत्र परिचयं कारयति, क्रोधाग्नि इति परिचयं कारयति। नाम मन्युः, क्रोधः अपि अस्माकं कृते आवश्यकमेव। कथम् आवश्यकं? देवतारूपेण आवश्यकं। तत् कथम् इति वयम् अग्रे पश्यामः। एकक्षणं। तत्र उभयत्र दृश्यते ऋग्वेदे मन्युसूक्तम् 83-84
तत्र दशममण्डले दृश्यते। मन्युः ऋषिः मन्युस्तापसः देवता मन्युः एव। छन्दसि भिन्नः भवति, पुनः किञ्चित् भेदः दृश्यते तावदेव। अतः अहं तद् वक्तुं न शक्नोमि, किन्तु क्विक्लि एकवारं ग्लान्स् कुर्मः तात्पर्यार्थं। प्रथममन्त्रः अस्ति, किम् उच्यते तत्र, मन्युः एव इन्द्रः, मन्युः बलं, अतः एव वयम् अपि अनुभवं कुर्मः, यदा अस्माकं कोपः भवति तदा शरीरे मनसः अपि शक्तिः अधिका भवति। मन्युः एव इन्द्रः इति उच्यते, मन्युः एव ईश्वरः। पुनः जातप्रज्ञः वरुणः अपि मन्युः अस्ति। ये मानवाः प्रजाः सन्ति ते मन्युमेव स्तुवन्ति। हे मन्यो तपः इति अस्माकं पित्रा सह अस्मान् त्राहि इति प्रार्थना अस्ति। तपः नाम किमर्थं तपः इति अस्माकं पित्रा सह इति उच्यते? यदा फार् नो रीजन् कोपं कुर्मः चेत् तपसः नाशः भवति। अतः का प्रार्थना अत्र? मन्युः कोपः भवेत् अस्माकं कृते, किन्तु तपसः नाशः न भवेत्। द्वितीयः मन्त्रः अस्ति, तत्र तृतीयः अस्ति, शत्रुनाशकः हे मन्युदेव, स्वयंभूः क्रोधरूपः सर्वदृक्षः सहनशीलः त्वं सङ्ग्रामेषु अस्मभ्यः शक्तिं देहि। अतः किम् अभवत्? सङ्ग्रामेषु मन्युः आहूतव्यः, न तु गृहे, न तु कार्यालये, न तु देवालये। यत् सङ्ग्रामः नाम युद्धभूमिः। यत्र युद्धभूमिः भवति, धर्मस्य परिरक्षणाय, धर्मस्य नाशाय एव मन्युः आहूतव्यः। अन्यथा वयं झट्टिति यत्र कुत्रापि मन्युम् आह्वानं कुर्मः चेत्, अथवा सहजतया एव कोपः भवति इति वयं वदामः, तदा किं भवति? अस्माकं गृहमेव सङ्ग्रामः भवति, युद्धभूमिः भवति, कार्यालयः एव युद्धभूमिः भवति। अग्रे, हे शत्रुसहनशीलः विश्वस्य धर्तः अहं तव अस्मि, एवम् अतः प्रतिगन्ता त्वं माम् उपागच्छ। हे वज्रिन् मन्यो माम् अभ्यावर्तस्व, आवां शत्रून् हनाव, बन्धुं मां सहायार्हम् इति बुध्यस्व। सो मन्यु कृते प्रार्थना अपि एवम् अस्ति, मन्युः अस्मान् धर्तव्यः नाम ನಾವು ಬಟ್ಟೆ ಹೇಗೆ ಹಾಕೋತೀವಿ, ವಯಂ ವಸ್ತ್ರಂ ಧರಾಮಃ ತಥಾ ಮನ್ಯುಃ धर्तव्यः। आवयोः मिलित्वा किञ्चित् तत्र साधनं करणीयम् अस्ति। किं तद्? शत्रूणां हननं। शत्रुहननकार्यार्थम् एव मन्युः आवश्यकः, अन्यथा न। तद् शत्रवः भवन्ति, तत्र एव मन्युः आहूतव्यः। अधुना तु वयं पश्यामः, यत्र अधर्मः भवति, यत्र शत्रवः भवन्ति, तत्र असहायता वयं प्रदर्शयामः। कथं मन्युदेवतायाः साहाय्यं वयं स्वीकर्तुं शक्यते इति वेदस्य दृष्टिः एव नास्ति। अत्र यदि पश्यामः चेत् स्पष्टतया दत्तमस्ति, यत्र वयं देवतारूपेण आराधयामः तत्र सा एव भावना अस्मान् रक्षति अपि, पुनः साहाय्यम् अपि कुर्वन्ति। मन्युदेवतायाः बहवः तत्र विशेषणानि दत्वा आराधनं दृश्यते। अतः इदानीं मया किञ्चित् अस्माकं लोकस्य कृते, व्यवहारस्य कृते कथम् एतस्य प्रयोजनं भवति इति 4 to 5 सन्दर्भाः निर्मिताः। ऐ थिङ्क् तस्य कृते समयः नास्ति। अहम्
यदा कदापि वदामि। एवं मम चिन्ता नास्ति भगिनि, एकस्य वा किञ्चित् कथयतु। एवं वा, अस्तु। अत्र मैन्दः वदति किं हनुमतः कृते एका समस्या सा वदति। अहं जानामि यत् मया कोपः न कर्तव्यः इति, किन्तु मम मित्राणि मां प्रभूतम् उद्वेजयन्ति, बाधन्ते च, मां सर्वदा अन्यथा एव परिगृह्णन्ति, अपार्थं कुर्वन्ति, कदाचित् मयि उपरि दोषान् आरोपयन्ति। कथमहं सोढामि? प्रतीकारं दर्शयितुम् अपि न शक्यते, यतोहि कोपः सोढव्यः, किं करवाणि इति प्रश्नः। हनुमान् वदति, पश्यतु, सिकतः अस्ति अत्र। सिकतानां स्थानं किं? भूमिः मध्ये भवति चेत् किमपि तस्य दोषः नास्ति। यदा वयं हस्ते स्वीकुर्मः तदा प्रयोजनं मनसि निधाय एव स्वीकुर्मः। तत्र किं प्रायेण क्याजल् इति वदामः खलु, तत्र निर्माणं वा करोमि अथवा खेलामि, प्रयोजनं मनसि कृत्य वयं स्वीकुर्मः, पुनः सर्वं समाप्य भूमेः एव स्थापयित्वा वयम् आगच्छामः खलु। तथा एव पाकशालायां किं भवति? लवणं भवति। लवणस्य स्थानं किम्? एकं पेटिकायां वयं स्थापयामः। यदि वयं हस्ते स्वीकुर्मः, मनसि प्रयोजनं निधाय एव स्वीकुर्मः, सूपस्य कृते वा कियत् स्थापनीयम् इति मनसि निधाय एव वयम् उपयोगं कुर्मः। समाप्य किं कुर्मः? तस्मिन् एव पात्रे वयं स्थापयामः। तदा एव लघु सूक्ष्मरूपतया चषकाः भवन्ति, तेषामपि तथा एव वयं कुर्मः। सामान्यतः तेषां स्थानं भवति पेटिका। यदि वयं स्वीकुर्मः चेत् मनसि प्रयोजनं निधाय एव स्वीकुर्मः, पुनः उपयोगं कृत्वा पुनः स्वस्मिन् स्थाने वयं स्थापयामः। एषं तु सामान्यः व्यवहारः। तथा एव भवतः अपि यत् कोपः अस्ति तस्य उद्भवस्थानं किं? परमात्मा। तद् मनसि स्थापयतु आदौ। तस्य उपयोगः अस्ति, कोपस्य उपयोगः अस्ति, कुत्र कथं कियत् उपयोगः कर्तव्यः इति विवेकस्य तत्र स्थानं कथं जानाति भवान्? अतः एव भवान् ध्यानसमये यत् भवतः हृदये अस्ति परमात्मा, जगतः कारणशक्तिः, तस्य कृते वदतु, मम परिस्थितिः एषा अस्ति। कोपः अत्यावश्यकः, कोपं विना बलं न वर्धते। कोपम् उपयोगं कृत्वा एकः कवचः इव धृत्वा कथम् एषा परिस्थितिः मया फेस् करणीया इति चिन्तयतु। सर्वं भवतः भावनाः के सन्ति ते डिप् करोतु परमात्मनि। सः विवेकशक्तिः अनन्तरं गत्वा परिस्थितेः किं फेस् अथवा चैलेंज करोतु। अतः किं मन्त्रम् एकं वदामि, I cannot hold my anger. भवान् स्वस्मिन् मनसि वा अन्यथा देहे वा न स्थापयतु। I will hand it over to the supreme power. भवान् किं करोतु? हृदयस्य साक्षीरूपेण साक्षात् परमात्मा अस्ति, तस्मिन् तत्सर्वं ददातु। ध्याने मग्नं भूत्वा परिस्थितेः तत्र वर्णनं करोतु। यदा मौनेन तत्र भवति तदा जगतः कारणं विष्णुः भवतः मनसि चिन्तनाः ददाति। किं कर्तव्यं, कथम् उपयोगं कर्तव्यं, कियत्, कथं सम्भाषणं करणीयं, कथं तत्र वाग्वादः करणीयः इति सर्वं विवेकः सः एव ददाति। तदेव वयं ट्यूषन् रूपेण अन्तः परमात्मा स्वयं ददाति इति। अग्रे अपरः अन्तिमः एकं वर्णयामि, अनन्तरं स्थगयामि। नीलः पृच्छति,
केवलः कोपः एव न खलु, सर्वेषामपि भावनानां एषा एव गतिः भवति। हर्षः वा भवतु, शोकः, भयं, दुःखम्, एतासां का गतिः भवति? ताः अपि मनः त्रासयन्ति खलु तर्हि इति। अतः हनुमान् वदति सत्यं, सर्वासां भावनानाम् एषा एव गतिः भवति। सामान्यतः अस्माकं मनः कथम् अस्ति? शान्तं भवति। यतोहि परमात्मनः उद्भूतं मनः, परमात्मा यदा शान्तः, स्वस्थः, सुन्दरः अस्ति, तथा एव अस्माकं मनः अपि शान्तं, सुन्दरं, स्वस्थम् अस्ति। यथा एतद् सहजतया एकं बलून् भवति तथा। यत्र भावनाः भवन्ति, बहु साधनं कृतं मया इति चिन्तनं भवति, तदा तत्र बल्ज् भवति, फिल् पूर्णं भवति। यथा बलून् पूर्णं भवति तथा अस्माकं मनः अपि वयं द्रष्टुं शक्नुमः, पूर्णं भवति, उद्युक्तं भवति मनः। तदा एव अस्माकं वयं सावधानतया तत्र व्यवहारं करणीयम्। पुनः कतिचन क्षणाः तत्र तथा भवति, अनन्तरं पुनः वयं स्वस्थं भवामः, सर्वदा तत्र सुखं न अनुभवामः, पुनः मनः स्वस्थं भवति। पुनः किमपि वयं तत्र भावना क्षणं भवति, तदा पुनः मनं पूर्णं भवति, पुनः तद् स्वस्थं भवति। एवं वृत्तेः यथा यथा भावनानां यथा यथा अनुभवः भवति, तदा तदा मनः अपि पूर्णं भवति। पासिटिव् वा भवतु, नेगेटिव् वा भवतु, तथा एव भवति। ते तत्र अस्मान् किं टीसिङ्ग् कुर्वन्ति चेत्, अन्यथा नेगेटिव् रूपेण वदन्ति चेत्, तदा एव भवति, मनं पूर्णं भवति, किन्तु नेगेटिव् भावनानां विषये पूर्णं भवति। यदि झट्टिति वयं तद् व्यक्तं कुर्मः, बಯ್ಯೋದು ಅಥವಾ ನಾನು ಹೀಗೆ ಮಾಡಿದೆ ಹಾಗೆ ಮಾಡಿದೆ ಹೇಳ್ಕೊಳ್ಳೋದು कुर्मः चेत्, यथा वयं बलून् बहिः एकं रन्ध्रं कुर्मः चेत् किं भवति? ड्राप् भूत्वा तत्र स्पिल् भवति जलं। तथा एव अस्माकं मनः अपि भवति। कथं? यदि वयं सर्वासां भावनानां व्यक्तं कृत्वा गच्छामः चेत्, मनः अपि तत्र रन्ध्रं, मनसः अपि रन्ध्रं भवति। गच्छता कालेन यथा बलून् पुनः फिल् कर्तुं न शक्नुमः, तथा एव अस्माकं मनः अपि पुनः फिल् कर्तुम् एव न शक्नुमः। अतः सर्वदा वयं लोके द्रष्टुं शक्नुमः, तेषां कृते सर्वं भवति, विद्या भवति, पुनः वित्तं भवति, पवर् भवति, तथापि तेषां मनसि शान्तिः न भवति, नेम्मदि इति वदामः, तद् न भवति। अतः किम् उच्यते? सर्वदा यदा यदा वयं भावनाः अनुभवामः, तदा मूलस्वरूपं किम् अस्ति? यथा वयं बलून् फिल् कुर्मः, ओपनिङ्ग् यत् अस्ति ततः एव यदि एम्प्टी कुर्मः तर्हि बलून् सर्फेस् न हानिः भवति। तथा एव मनसः भावनानां प्रवेशः स्थानं किं? परमात्मा। यदि एम्प्टी अपि परमात्मनि एव कुर्मः, यदा मम बहु सन्तोषः भवति तदापि अहं सर्वं गत्वा परमात्मनि एव अहं ददामि। दुःखं भवति, परमात्मनि एव स्थापयामि। सुखं भवति, परमात्मनि एव स्थापयामि। यत्किञ्चित् अहं विजयं प्राप्नोमि, परमात्मनि स्थापयामि। पुनः अपजयं भवति, परमात्मनि स्थापयामि। यत्र उद्भवस्थानम् अस्ति तत्र एव वयं गत्वा स्थापयामः चेत् मनसः किमपि हानिः न भवति। अतः किम् उच्यते? एमोशन्स् आर् टु नर्चर्, एमोशन्स् आर् टु नर्चर्, डोण्ट् पञ्चर्, देन् बी मेच्योर् इति एकम्। अतः एकं मया किम् एक्साम्पल् स्वीकृतम्। आपणं गच्छामः, यदि सः वदति अहं पील्
तत्र स्किन् ये भवति तद् निष्कास्य ददामि इति वदति चेत् मास्तु, अहं रूप्यकाणि ददामि किन्तु पील् सहायेन अलाङ्ग् वित् पील् ददातु इति वदामः। तत्र अस्माकं विवेकः अस्ति, कुत्र पील् आवश्यकं, खादनसमये वयं पील् निष्कासयामः, क्रयणसमये पील् स्थास्यामः, पील् तत्र भवति, त्वक् तत्र भवति, तत्र विवेकः अस्ति कदा भवितव्यं कदा न भवितव्यम् इति। तथा एव पाकगृहे एलः भवति, कुत्र स्थापनीयं कुत्र न स्थापनीयम् इति अस्माकं विवेकः अस्ति। न तु वयं वदामः सारः करणसन्दर्भे बहिः निष्कासयतु, पायसस्य कृते आवश्यकं पुनः आनयतु इति न वदामः। तद् पाकगृहे भवति एव, किन्तु उपयोगः न वयं कुर्मः। तथा एव भावनाः स्वयं न सम्भूताः, भावनाः परमात्मनि सम्भूताः, परमात्मनः तद् सर्वे भावनाः कस्य परमात्मनः अस्ति। अतः वयं किं करणीयं, तद् विवेकरूपेण उपयोक्तव्यं, कदा कुत्र केन निमित्तं कस्मै इति विवेकरूपेण उपयोक्तं। विवेकः कुतः आगच्छति, तस्य निमित्तमेव विश्वं देवताः सन्ति। यदि वयं सर्वासां भावनानां देवतारूपेण वयम् उपयोगं कुर्मः, देवतेभ्यः एव वयं दद्मः, तदा एव अस्माकं कृते देवताः विवेकं दास्यन्ति, तदा एव मनसः पुनः बुद्धेः तत्र किं सामरस्यं भवति। एषा स्थितिः यत्र भवति सः एव धर्मः इति उच्यते। कः समयः अभवत्? बहु सम्यक् भगिनी, बहु सम्यक्, बहु समीचीनम्। अतः बहु तत्र वन्दे भारत वेगेन भवती गच्छति, अतः एव समापयतु इत्युक्तवती अहं मध्ये स्थगनं, यतोहि सम्यक्तया न समाप्तं चेत् पुनः तत्र का भावना भवति न जानामि, किन्तु मया कतिवारं रिहर्सल् कृतवती, अत्र आगत्य सर्वं ब्लाङ्क् अभवत्। नास्ति नास्ति, अवगच्छामि एकहोरायां सामान्यरूपेण अपि ये पदाः आवश्यकाः तेषामपि तत्र अपोहनं जातम्। तत्तु अस्माकं सर्वेषां भवत्येव, किन्तु एकहोरायां तत् सर्वं समापनीयम् इति त्वरा तत्र सम्यक् दृश्यते स्म। केऽपि किमपि प्रष्टुम् इच्छन्ति वा? प्रश्नान्? बहु उत्तमं भगिनी, धन्यवादः महोदय। मम विषयः, परन्तु अहमेव विद्यार्थिरूपेण केचन विषयान् ज्ञातवान् अद्य। उत्तमम् उत्तमम्। धन्यवादः। तत्र धनञ्जय आचार्यः किमपि वक्तुम् इच्छन्ति? अहं एतदर्थमेव प्रतीक्षां करोमि स्म, श्रीराम महोदयः किं वदति। सः वैद्यः अस्ति, मनोवैद्यः अस्ति। यदि सः आं सत्यं सम्यक् अस्ति, सः सम्यक् अस्ति इति वदति चेत् सम्यक् अस्ति इति सिद्धम् इति एकः विषयः। अपरश्च विषयः वक्तव्यः आसीत्, यथा रामायणप्रसङ्गं बहु सुन्दरतया भवती उक्तवती। अपि च मन्योः विषये अपि सम्यक् मन्युसूक्तं स्वीकृत्य प्रतिपादितवती। मम मनसि अयं विषयः एवम् आगतः, यथा भगवान् किमर्थम् अवतारं स्वीकरोति इत्युक्ते अस्मान् बोधयितुं, भावनानां प्रकटनं वा भावनानां निग्रहं वा कथं कर्तव्यम् इति भगवान् बोधयितुमेव अवतारं स्वीकरोति इति भवती अपि प्रस्तुतौ उक्तवती। भागवते अपि अस्ति, मर्त्यावतारस्तु इह मर्त्यशिक्षणम्, मर्त्यावतारस्त्विह मर्त्यशिक्षणं रक्षोवधायैव न केवलं हरेः कुतोऽन्यता स्युः रमतस्व आत्मनः सीताकृतानि व्यसनानि ईश्वरस्य। यः स्वानन्दः अस्ति, यः आनन्दरूपः अस्ति भगवान्, सः किमर्थं वा यो सीता गतवती, सीता कुत्र अस्ति, सीता कुत्र अस्ति इति किमर्थं वा सः दुःखम् अनुभवति। नाम भावनाः प्रकटयितुमेव सः भगवान् अवतारं स्वीकरोति इति तत्र उक्तम्।
तद्वत् इदानीं भवत्याः प्रस्तुतेः अनन्तरम् अहम् एवं चिन्तयामि, यथा मन्युः क्रोधः इति उक्तवती, प्रायः नरसिंहस्य अवतारः अपि एतदर्थं वा, मन्युः कथं भवेत् इति प्रकटयितुम् एव वा भगवान् नरसिंहरूपं स्वीकृतवान् वा? किमर्थमित्युक्ते अस्माकं मन्युः व्यर्थः न भवेत्। सत्यम्। हिरण्यकशिपुसदृशस्य दुष्टस्य संहाराय प्रह्लादसदृशस्य तद्भक्तस्य पालनाय यदा अस्माकं मन्युः भवति, तर्हि तस्य मन्योः सार्थक्यं भवति। केवलं यत्र कुत्रापि तस्य उपयोगः भवति चेत् तर्हि तादृशस्य मन्योः मौल्यमेव न भवति। अतः एव प्रायः भगवान् मन्युः अपि एतादृशः भवितुमर्हति इति सूचयितुम् एव। तथापि मम अब्सर्वेशन् अस्ति आचार्य, आधुनिक पेरेण्टिङ्ग् किमर्थं क्लेशः भवत् अस्ति इत्युक्ते एषा एव परिस्थितिः स्यात्। अस्माकं पूर्वजाः मन्यु सम्यक् रीत्या उपयोगं कृतवन्तः। ಇವಾಗ ಏನಾಗ್ತಾ ಇದೆ, ಮಕ್ಕಳಿಗೆ ಜೋರ್ ಮಾಡಕ್ಕೆ ಹೆದರಿಕೆ ಆಗತ್ತೆ, ದಂಡಿಸಕ್ಕೆ ಹೆದರಿಕೆ ಆಗ್ತಾ ಇದೆ. ಎಲ್ಲಿ ಏನ್ ಸಿಟ್ ಮಾಡ್ಕೊಂಡು ಒಂದ್ ಕ್ಷಣ ಕಣ್ಣು ಬಿಟ್ಟು ನೋಡಿದ್ರೆ ನಾವೆಲ್ಲ ಹೆದರ್ತಾ ಇದ್ವಿ. ಇವಾಗ ಅದು ನಮಿಗೂ ಗೊತ್ತಿಲ್ಲ, ಎಲ್ಲಿ ಭಗವಂತನಿಂದ ನಾವು ಪಡೆದು ಸ್ವಲ್ಪ ಸಿಟ್ಟಿಡ್ಬೇಕು, ಸ್ವಲ್ಪ ಹೆದರಿಕೆ ಇಡ್ಬೇಕು, ಅದಿಲ್ಲ ಇವಾಗ. ಸತ್ಯ. ವಸ್ತುಗತ್ಯ ಹೃದಯ तेषां क्रोधः नासीत्, किन्तु मुखे क्रोधं दर्शयन्ति स्म। सत्यम्। इदानीं तादृशमपि अस्माभिः न क्रियते। वस्तुगत्या तदावश्यकं अस्य अभिप्रायः ताडनं कर्तव्यम् इति न, परन्तु कश्चन क्रोधस्तु प्रदर्शनीयः। तत् सात्विकक्रोधः इति। सात्विकक्रोधः भवति। सात्विकः क्रोधः प्रायः सत्यं सर्वं नाम प्रत्येकस्मिन्नपि बहु वक्तव्यमस्ति भवत्याः प्रस्तुतेः विषये, समयः अधिकः नास्ति, परन्तु नाम प्रत्येकम् आधुनिककाले तस्य प्रदर्शनं कथं आचार्य न श्रूयते, ध्वनि भग्नं भवति आचार्य। सम्यक् उक्तवती, विस्ताररूपेण न श्रुतम् आचार्य, क्षम्यताम्, समस्या अस्ति। मध्ये मध्ये कन्नड श्रूयते वा? समस्या अस्ति। श्रूयते न, प्रस्तुतिः सम्यक् आसीत्, तदेव पर्यन्तं सर्वापि प्रस्तुतिः उत्तमा आसीत्। मध्ये कन्नडभाषा आनीता इति कारणेन श्रूयते वा? श्रूयते आचार्य। अस्तु अहं यात्रायाम् अस्मि इति कारणेन त्रुटिः भवति, खण्डितं भवति। अस्तु, सम्यक् आसीत् भगिनि, पुनः अनन्तरं दूरवाणीं करोमि अहम्। अस्तु आचार्य, धन्यवादः। धन्यवादः भगिनी। धन्यवादः। एङ्गर् मैनेज्मेण्ट् कर्तुं शक्यते? एङ्गर् मैनेज्मेण्ट् अहं बालेभ्यः वदामि, लेट्स् एण्डेञ्जर् एङ्गर् इति। बट् एङ्गर् डिनयल् न करणीयम्। अस्तु।